नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सर्वेभ्यो नमो नमः। मम नाम तपनीता कुंडिया। अहं केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री सदाशिव परिसरे शिक्षाशास्त्रे प्रथम वर्षे पठामि। अधुना अहं शिक्षणाधिगमयोः शैक्षिक प्रविधि इति विषये किञ्चित् वच्मि। मम शीर्षकः अस्ति शैक्षिक प्रविधेः शाखाः। प्रथमतः जानीमः शैक्षिक प्रविधि किम्। शैक्षिक प्रविधिः इति द्वे पदाः सन्ति। प्रथमं भवति शैक्षिक, द्वितीयं भवति प्रविधिः। शैक्षिक किम्? शिक्षा नाम आजीवन प्रचल्यमान प्रक्रिया भवति। शिक्षा द्वारा सर्वांगीण विकासः जायते। शिक् धातोः टाक् प्रत्यय शिक्षा शब्द निष्पन्नः। शिक्षायाः आङ्ग्लः भवति एजुकेशन। एजुकेशन लाटिन् भाषायाः एजुकेयर, एजुसेयर, एजुकेटर इति द्वयोः शब्दात् आगच्छति। शिक्षायाः परिभाषा तैत्तरीय उपनिषत् मतानुसारेण सा विद्या या विमुक्ते भवति। जगद्गुरु शंकराचार्य मते शिक्षा नाम आत्मसाक्षात्कार भवति। द्वितीय भवति प्रविधिः। प्रविधिः आङ्ग्लः भवति टेक्नोलॉजी। ग्रीक भाषायाः टेक्निक् शब्दात् आगच्छति। इत्यर्थः भवति कलाः। प्रविधिः नाम दैनन्दिन जीवने वैज्ञानिक ज्ञानस्य प्रयोगविधिः प्रविधिः इति उच्यते। प्रविधिः आधारः भवति विज्ञानं। वैज्ञानिक शैक्षिक प्रविधिः वैज्ञानिक ज्ञानस्य व्यवहार कार्येषु क्रमबद्ध प्रयोग अथवा प्रायोगिक कार्यनिमित्तं संगठित ज्ञानं। व्यवहारस्य कार्याणां खण्डेषु अखण्डेषु च विभाजनम्। अर्थात् प्रविधिः पाठ्यवस्तूनि क्षुद्रेषु अर्थेषु विभाज्य क्रमबद्धरूपेण स्थापयन्ति। यन्त्राणां प्रयोगेन सम्यक्तया शिक्षणाधिगमप्रक्रियाः सुसङ्गठिता कृत्वा छात्रेषु उत्पादनं च तेषाम् अधिगमः प्रभावपूर्णं करोति। शैक्षिक प्रविधिः परिभाषाः E.M. बटर् महोदय मतानुसारेण ज्ञानस्य व्यवहारे विनियोग प्रक्रिया एव शैक्षिक प्रविधिः। The process of application of behavior of knowledge is educational technology. B.C. मैथ्यूस् महोदय मतानुसारेण क्रमबद्ध विधिना विकास तत् व्यवहारिक ज्ञानं च शैक्षिक प्रविधि इति उच्यते। तत्परं जानीमः शैक्षिक प्रविधिः शाखाः। शैक्षिक प्रविधिः त्रयः शाखाः सन्ति। प्रथमः शिक्षण प्रविधिः, द्वितीय अन्वेषण प्रविधिः, तृतीय भवति व्यवहार प्रविधिः। प्रथमं जानीमः शिक्षण प्रविधिः। यदा शिक्षणस्य चिन्तनम् अस्माभिः क्रियते तथा अस्माकं सम्मुखे त्रयः प्रश्नाः उद्भासन्ते। प्रथमं भवति कथं पाठः पठनीयः, द्वितीयं भवति किम् अस्माभिः पठनीयं, तृतीयं भवति किमर्थं पाठः पठनीयः। एतेषां प्रश्नानां समाधानाय शिक्षणस्य आवश्यकता वर्तते। शिक्षणम् एका स्व उद्देश्यपूर्णा प्रक्रिया अस्ति। शिक्षणस्य मुख्यरूपेण तत्त्वद्वयः वर्तते। प्रथमं भवति पाठ्यवस्तु, द्वितीयं भवति सम्प्रेषणं च। शिक्षणप्रविधिः उभे तत्त्वः सम्मिलितं भवति। पाठ्यवस्तुमाध्यमेन छात्रशिक्षकयोः मध्ये कक्षासम्प्रेषणं भवति। अतः वक्तुं शक्यते यत् शिक्षणप्रविधिः माध्यमेन शिक्षणस्य मुख्यतत्त्वयोः मध्ये सार्थक सम्बन्धः स्थाप्यते। प्रविधिः अनेन शिक्षणस्य समुचितविधिना प्रविधिना नीतिना च प्रयोगः क्रियते। मोरिसन्, डेविस्, हार्वर्ड् आदि शिक्षाविधिनां प्रविधिः अस्य विकासे महत्त्वपूर्णं योगदानं वर्तते। 1962 तमे वर्षे I.K. डेविस्, रॉबर्ट ग्लेसर
विभागेषु विभाजनं कृतः। प्रथमं भवति नियोजनं प्लानिंग, द्वितीयं भवति व्यवस्थापनं ऑर्गनाइजेशन, तृतीयं भवति मार्गदर्शनं लीडिंग, चतुर्थं भवति नियन्त्रितं वा कंट्रोलिंग। शिक्षण प्रविधिः वैशिष्ट्यं शिक्षण प्रविधि माध्यमेन ज्ञानात्मिका क्रियात्मिका भावात्मिका च उद्देश्य प्राप्तिः भवति। शिक्षणस्य मुख्य तत्त्वयोः मध्ये सम्बन्धः जायते। शिक्षण अधिगम व्यावहारिक प्रयोगात्मक च कर्तुं निर्देशयति। शिक्षणे प्रक्रियायां सुदृढ प्रभावशाली च कर्तुं शक्यते। प्रविधि शिक्षण सिद्धान्तानां प्रतिमानानां च निर्माणं करोति। प्रविधिस्मिन् व्यावहारिक प्रविधि अनुदेशनात्मक प्रविधि च मिलित्वा च एव कार्यं सम्पादयति। द्वितीयः भवति व्यवहार प्रविधि। व्यवहार प्रविधि शैक्षिक प्रविधेः एक महत्वपूर्णम् अङ्गम् अस्ति। शिक्षणस्य प्रमुख उद्देश्यः भवति छात्राणां व्यवहारेषु आपेक्षिक परिवर्तनम् आनयनम्। छात्राणां व्यवहारेषु परिवर्तनम् आनयनं शिक्षणे मनोवैज्ञानिक सिद्धान्तानां प्रयोगः क्रियते। व्यावहारिक प्रविधेः प्रमुख कार्यं भवति कक्षा व्यवहारस्य अध्ययनं निरीक्षणं विश्लेषणं मूल्याङ्कनं च। शिक्षणस्य मुख्य तत्त्वयोः द्वे भवति पाठ्यवस्तु कक्षा संश्लेषणं च। शिक्षक पाठ्यवस्तु माध्यमेन शिक्षण प्रक्रिया चालयति। प्रक्रियायां अनेका क्रियाः क्रियन्ते। क्रियानुरूपं छात्राः अनुक्रिया अपि कुर्वन्ति। एवं प्रकारेण छात्रशिक्षकयोः मध्ये अन्तर्क्रियाः प्रचलन्ति। छात्रस्य अनुक्रिया सम्यक् अस्ति चेत् तस्य व्यवहारस्य परिवर्तनम् आनयनं भवति। व्यावहारिक प्रविधि न केवलं छात्राणां व्यवहारे परिवर्तनम् आनयनम् अपि तु शिक्षकाणां व्यवहारे अपेक्षित परिवर्तनम् आनयनम्। शिक्षकेषु सर्वेषु जन्मजातगुणाः न विद्यन्ते, परन्तु उपयुक्त प्रशिक्षणमाध्यमेन तेषु गुणानां विकासः कर्तुं शक्यते। उदाहरणपूर्णं सूक्ष्मशिक्षणं वा माइक्रो टीचिंग, अभिक्रमिक अनुदेशन, अंतर्निहित विश्लेषण इत्यादयः। बीएफ सिंगर ब्लेंडर आदयः अस्य प्रविधेः प्रतिपादकाः सन्ति। शैक्षिक प्रविधेः वैशिष्ट्यम् अस्य आधारः भवति मनोवैज्ञानिकः। ज्ञानात्मिक क्रियात्मिक पक्ष विकासः भवति अस्य उद्देश्यः। अत्र कोमलवस्तु उपागमस्य प्रयोगः क्रियते। नूतन विधिनां प्रविधीनां च प्रयोगः क्रियते। प्रविधेः मुख्य उद्देश्यः भवति कक्षा व्यवहारे अपेक्षित परिवर्तनम् आनयनम्। प्रविधेः वैज्ञानिकरीत्या शिक्षणस्य मूल्याङ्कनं करोति। तृतीयः भवति अनुदेशन प्रविधिः। शिक्षण प्रक्रिया अनुदेशनस्य स्थानं सर्वोपरि वर्तते। शिक्षणे एव अनुदेशनं समाहितः अस्ति। मानवस्य अधिगम अनुदेशनद्वारा सम्भवति। अनुदेशनस्य अर्थः भवति सूचना प्रदानम्। अनुदेशनात्मक प्रविधि उपलब्ध साधनानां सन्दर्भे आवश्यकता अनुसारं तेषां प्रयोगः करोति। प्रविधि अयं शिक्षण प्रक्रिया छात्रान् अभिप्रेरयति। सूचना प्रदानस्य कार्यं शिक्षकः विना अपरः कोऽपि कर्तुं शक्नोति। अस्मिन् अवस्थायां शिक्षकः छात्रयोः मध्ये अन्तर्क्रिया न भवितुम् अर्हति। अनुदेशनात्मक प्रविधि दृश्य श्रव्य साधनानां साहाय्येन कक्षायाः बहिः अपि पाठ्यवस्तूनां प्रस्तुतीकरणं कर्तुं शक्नोति। पाठ्यवस्तु खण्डेषु अखण्डेषु च विभज्यते। तार्किकक्रमेण च प्रस्तूयते। ग्लेसर ग्लेमर स्किनर आदयः विद्वांसः प्रविधेः विकासे महत्त्वपूर्णं योगदानं कृतवन्तः। अनुदेशनात्मक प्रविधेः वैशिष्ट्यम् अनुदेशनात्मक प्रविधि आधारः मनोविज्ञानं च अस्ति। अस्य प्रमुख कार्यं भवति सूचना प्रदानं। प्रविधिः द्वारा केवल ज्ञानात्मक उद्देश्यस्य प्राप्तिः भवति। पाठ्यवस्तूनां चयनं प्रस्तुतीकरणं विश्लेषणं च विद्यन्ते।
वैयक्तिक भिन्नता दृष्ट्या शिक्षणस्य अवसरः दीयते। स्वयं शिक्षणविधिना प्रयोगः क्रियते। वैज्ञानिकरीत्या छात्राणां मूल्याङ्कनं करोति। शिक्षकस्य अनुपस्थिते अपि छात्राः स्वयं शिक्षणे प्रयुक्ताः भवन्ति। इति त्रयः भवति शैक्षिकप्रविधेः त्रयः शाखाः। धन्यवादः।